परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। नारायणं निखिलपूर्णगुणैकदेहं निर्दोषम् आप्यतमम् अपि अखिलैः सुवाक्यैः अस्योद्भवादिदम् अशेषविशेषतोऽपि वन्द्यं सदा प्रियतमं मम सन्नमामि। श्रियः पत्ये नित्या अगणितगुणमाणिक्य विशदप्रभावोल्लासोपहतसमलाद्यसमसे जगज्जन्मस्थेमप्रलयरचनाशील वपुषे नमो अशेष आम्नाय स्मृतिहृदयदीप्ताय हरये। येन प्रादुरभावि भूमिवलये व्यस्तादिगोसन्ततिः प्राबोधिश्रुतिपङ्कजं करुणया प्राकाशितत्वं वरं ध्वान्तं ध्वंसवनायि साधुनिकरश्चाकारि सन्मार्गगः तेन व्यासदिवाकरेण सततं मात्याजि मे मानसं व्याप्तिर्यस्य निजे निजेन महसा पक्षे सपक्षे स्थितिः व्यावृत्तिश्च विवक्षतोऽथ विषये सक्तिर्न वै बाधिके नैवास्ति प्रतिपक्षयुक्तिरचलं शुद्धं प्रमाणं समे भूयात् तत्त्वविनिर्णयाय भगवान् आनन्दतीर्थो मुनिः। भवति यदनुभावात् एडमुकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्रज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। क्रमानिवासोचितवासभूमिः सन्न्यायरत्नावलिजन्मभूमिः वैराग्यभाग्यो मम पद्मनाभ सीतां ताब्दिर्भवताद्विभूत्यै पदवाक्यप्रमाणज्ञान् प्रतिवादिमदच्छदः श्रीमदक्षोभ्यतीर्थाख्यान् उपदिष्टे गुरुन्मम श्रीमदानन्दतीर्थार्य सन्मनः सरसीरुहि अनुव्याख्याननलिने चञ्चरीकति मे मनः। न शब्दाब्दो गाढाः न च निगमचर्चासु चतुराः न च न्याये प्रौढाः न च विदितवेद्या अपि वयं परं श्रीमत्पूर्णप्रमतिगुरुकारुण्य सरणिं प्रपन्नाः मान्याः स्मः किमपि च वदन्तोऽपि महताम्। सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं तमचिन्त्यं हेतुमदोषं नमस्यामः। भाष्ये अथातो ब्रह्मजिज्ञासा अथातः शब्दौ अत्र आनन्तर्यहेतुभावयोर्भवतः इत्यादिकं ह्यः अस्माभिः प्रतिपादितम्। अत्र पुनः अद्य आनन्दो ब्रह्मेति व्यजानात् इति तैत्तरीयश्रुतिर्वर्तते। नित्यज्ञानादिगुणकञ्च परस्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च इति भगवतः नित्यज्ञानादिगुणत्वं वर्तते। तेषां ते गुणाः भगवत्स्वभावरूपाः इति एतत् सर्वं प्रतिपादितम्। अनन्तरम् उक्तं सर्वस्य शरणं सुहृत्। भगवान् वर्तते सर्वस्यापि प्राणिनः सर्वस्यापि मनुष्यस्य भगवान् सर्वस्य शरणं सुहृत् वर्तते। सः भगवान् सर्वेषां कृते शरणं वर्तते सुहृत् वर्तते। शरणं सः सर्वेषां जनानां कृते बन्धुः वर्तते। अनन्तरं सुहृत् बन्धुः वर्तते। शरणं वर्तते भगवान् एव आश्रयः अस्माकम् इत्यर्थः। अनन्तरं भावग्राह्यम् अनीडाख्यम् इति उक्तं। तत्र भावैः ग्रहणीयो वर्तते
अयं भगवान् विष्णुः इति उच्यते। अतः भावग्राह्यम् अनीडाख्यम् इति उक्तम्। अनीडाख्यम् इत्यस्य अर्थः कः? तस्य नीडं नाम गृहम्, आश्रयः इत्यादिकम्। ये अत्रैव पूर्णरूपेण भगवान् वर्तते इति न शक्यं वक्तुम्, यतः सर्वत्र व्याप्तो वर्तते भगवान्। अतः अनीडाख्यं विभुम् अपि इत्यर्थः। सर्वस्य शरणं सुहृत् इत्युक्तम्। शरणं सुहृत् अत्र भावग्राह्यम् इति उक्तं। भावैः अयं भगवान् ग्राह्यो भवति। शरण्य सौहार्द भक्तिवश्यता इत्यादयः सेव्यत्वहेतवः धर्माः प्रोक्ताः। अतः भावशब्देन सः इदानीं शरणार्हो वर्तते। अर्थात् शरणागतानां रक्षणं कर्तव्यं। सौहार्दं सर्वत्र अस्माभिः प्रदर्शनीयं। भक्तिवश्यः वर्तते इति। अतः एतादृशगुणानां स्वीकरणेन भगवान् भक्तिग्राह्यो भवति, भावग्राह्यम् इत्युक्तम्। अनीडाख्यम् इत्यस्य सः विभुः वर्तते इति भावः। भवतां पुस्तके किं वर्तते इति पश्य। मूले वर्तते किल, भाष्ये वर्तते। भावग्राह्यं भावग्राह्यम् अतः भावेन सह ग्रहणीयः, अतः ग्राह्यः भवति। अतः भावग्राह्यम् इति भवति। भावग्राह्यम्। अनन्तरं गोपालतापनी इति उपनिषद्वर्तते। तत्र नित्यसुखं ब्रह्मणि वर्तते इत्यस्य प्रमाणं तस्याम् उपनिषदि उक्तम् इत्युच्यते। अतः तं कृष्णं पीठस्थं सिंहासने विराजमानम् सर्वस्य शरणं सुहृत् भावग्राह्यम् अनीडाख्यम् इति श्वेताश्वतर उपनिषदि उक्तम्। नित्यसुखदत्वं वर्तते भगवती। तं पीठस्थं ये तु यजन्ति धीराः तेषां सुखं
शाश्वतं नेतरेषाम् इति गोपालोपनिषदि उक्तम् इति अत्र भाष्ये उच्यते। तं पीठस्थं हरिं तं श्रीकृष्णं पीठस्थं सिंहासने विराजमानं श्रीकृष्णं भजन्ति यजन्ति ये धीराः तेषां शाश्वतं सुखम् उपलभ्यते। अन्येषां पुनः ये श्रीकृष्णं नैव उपासनां कुर्वन्ति तेषां पुनः न उपलभ्यते इति उक्तम्। तथा च साङ्गं इति उक्तम्। एवञ्च साङ्गं शिक्षादिषडङ्गसहितं सशिरस्कं सोपनिषादं नित्यानित्य इति एतत् सर्वम् उत्तरत्र उच्यते। अनन्तरं किम् उक्तं? काम्यकर्मणां हेयता तु तृतीये वक्ष्यते इति उक्तम्। काम्यकर्मणाम् अनन्तरम् इति वक्तव्यं स्यात्, कुतो वा न उच्यते इति चेत् नैव काम्यकर्मणां हेयत्वं पुनः साधनाध्याये अस्माभिः पूर्णरूपेण निरूप्यते। इदानीं न निरूप्यते। तस्य हेयत्वं कुतः इति तत्र निरूप्यते। तथा च इदानीं किं सम्पन्नम्? अथ इत्यस्य अर्थः कः इदानीम् इति चेत् साङ्गं सशिरस्कञ्च वेदमधीत्य तदर्थान् आपाततः अधिगम्य तत्त्वयुत्प्रसङ्गेन नित्यानित्य विवेकतः अनित्य वितृष्णे नित्य विशेष अवगतये चतुर्लक्षण्यां प्रवर्तत इति एतावत् सम्पन्नम्। एवञ्च साङ्गं सशिरस्कञ्च वेदं। सशिरस्कं नाम किं? वेदाः शिरस्थाने, वेदानां शिरस्थाने वर्तन्ते उपनिषदः। शिरस्थाने वर्तन्ते। सर्वेषु वेदेषु 4 अङ्गानि सन्ति। संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषत् इति। तत्र उपनिषत् पुनः वेदानां शिरस्थाने वर्तते। अतः सशिरस्कम् उपनिषत् सहितम् इत्यर्थः। अतः साङ्गं नाम शिक्षा व्याकरणं कल्पः निरुक्तं ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्याहुर्मनीषिणः इति वर्तते। एवञ्च शिक्षादिषडङ्गसहितं सशिरस्कं सोपनिषदं तत्र ज्ञात्वा अधीत्य तदर्थान् आपाततः अधिगम्य वेदानाम् अर्थावगमः भवति वा इति चेत् आपाततः वेदानाम् अर्थः अस्माभिः अनुचिन्तनीयः। आरम्भे एव ब्रह्मसूत्राणाम् अध्ययनात् पूर्वमेव वेदान् अधीत्य तस्य आपाततः यो अर्थः वर्तते तमर्थं ज्ञातव्यं भवति। अतः सशिरस्कं साङ्गं वेदम् अधीत्य, अतः वेदस्य अध्ययनानन्तरं, वेदस्य अध्ययनं नाम किमुक्तं? मीमांसासूत्रे किमुच्यते इति चेत् स्वाध्यायो अध्येतव्यः इति सूत्रं वर्तते। स्वाध्यायो अध्येतव्यः इति सूत्रस्य अर्थः कः? अर्थज्ञानपूर्वकम् अध्ययनं करणीयम् इत्येव भाष्ये लिखितम्। अतः अर्थज्ञानसहितस्य वेदाध्ययनस्य इदानीम् अत्रापि स्वीकरणीयं भवति। यदि वेदस्य योऽयमर्थः भगवद्गुणपरतया सुष्ठु निरूपितो वर्तते, यदि स एव अर्थः पूर्वमेव यदि अस्माभिरधीयते तर्हि पुनः ब्रह्मसूत्राणाम् अध्ययनस्य आवश्यकता न भवति। यतः वेदेषु सर्वेषु
पूर्णरूपेण भगवत्स्वरूपं प्रतिपादितं वर्तते। अतः सम्यगेव यदि सार्थज्ञानं यदि वेदमधीयते तर्हि ब्रह्मसूत्राणाम् आवश्यकता न भवति। अतः उच्यते तथा न अध्ययनं किञ्चित् आपाततः यो अर्थः प्रतिभासते तमर्थं स्वीकृत्य साङ्गं वेदम् अध्ययनं सशिरस्कं साङ्गं वेदम् अधीतव्यम्। अध्ययनानन्तरम् अधिगम्य तत्त्ववित् प्रसङ्गेन तद् उक्तम्। तत्त्ववित् प्रसङ्गो नाम कः? इदानीं तत्त्ववित् प्रसङ्गः इत्यस्य पूर्वमेव अस्माभिरुक्तं। तत्त्वविदां ज्ञानिनां प्रसङ्गः सम्बन्धः अस्माभिः कथमपि सम्पादनीयः। यदि ज्ञानिनां सहवासः तत्त्वज्ञानां सहवासः यदि न भवति तर्हि अध्येतुं न शक्यते। अतः तत्त्ववित् प्रसङ्गेन नित्यानित्यविवेकतः इदं वस्तु नित्यम् इदम् अनित्यम् इति विवेकज्ञानं सम्पाद्य तत्र अनित्यवितृष्णे अनित्ये वस्तुनि तृष्णा न भवेत्। अनित्ये वस्तुनि वितृष्णे तृष्ण अभावे सति तत्र इच्छा नैव करणीया। अनित्यानि सर्वाण्यपि अत्र वस्तूनि उपलभ्यन्ते, विषयपदार्थाः अनित्याः उपलभ्यन्ते, तेषु पुनः अस्माकं विशेषरूपेण तृष्णा न भवेत्। तत्र किञ्चित् वैराग्यम् आवश्यकं। पूर्णरूपेण वैराग्यमिति न, किञ्चित् वैराग्यं सम्पादनीयं। वितृष्णे सति नित्यविशेष अवगतये नित्यः कः? नित्यो नित्यानां चेतनश्चेतनानाम् इति उक्तम्। अतः नित्यः कः? भगवान्। तस्य विशेष अवगतये वेदाध्ययनकाले एव भगवत्स्वरूपं प्रति किञ्चित् अधीतम् अवगतं वर्तते। अतः नित्यविशेष अवगतये नित्यस्य भगवतः विषये विशेषरूपेण ज्ञानार्थं ब्रह्मसूत्राणाम् अध्ययनं कर्तव्यं। चतुर्लक्षण्यां प्रवर्तते। अतः ब्रह्मसूत्राणाम् अध्ययने अधिकारी प्रवर्तते इत्यर्थः। तत्र उच्यते नित्यानित्य इति। अत्र नित्यं जगत् वर्तते। जगत् नित्यानित्य इति जगद्ब्रह्मणोः अनित्यत्व नित्यत्वाभ्यां भेदं विज्ञाय जगद्वर्तते, जगत् सर्वम् अनित्यं, भगवान् पुनः विष्णुः पुनः नित्यः इति विज्ञाय अनित्ये जगति वितृष्णः सन् नित्यस्य ब्रह्मणः विशेष अवगतये चतुरध्याय्यां निविष्टः स्यात्। चतुरध्यायं प्रति प्रवेशः करणीयः इति उक्तम्। तत्र विशेष अवगतये इति वर्तते। विशेषस्य अवगमनं नाम किं? नित्यविशेष अवगतये इति वर्तते। विशेषः अवगतये इत्यस्य अर्थः कः? विशेषाश्च रूपगुण अभिधान धाम परिकरादयः बोध्याः इति लिखितम्। ब्रह्मणि एते विशेषाः सन्ति। अर्थात् ब्रह्मणः रूपाणि गुणाः नामानि धाम आश्रयः इति धाम परिकरादयः विशेषाः इति ज्ञातव्याः। तेषां ज्ञानार्थम् अस्माभिः ब्रह्मसूत्रेषु प्रवृत्तिः कार्या इति उक्तम्। अथात् इत्यत्र
तत्त्ववित् प्रसंग आनन्तर्यम् अथशब्दार्थो भाषितः तदपि उच्यते। इदानीम् अन्येषां मतम् इदानीं खण्डयति अयं भाष्ये। अथ इत्यस्य अधिकारसम्पत्त्यनन्तरम् इति उक्तम्। अस्माभिः अथ इत्यस्य अर्थः कः इति इदानीम् एतद्भाष्यरीत्या उपवर्णितः। एतद्भाष्यरीत्या किम् इति उपवर्णितः? अथ शब्दस्य साङ्गं सशिरस्कञ्च वेदमदित्या तदर्थान् आपाततः अधिगम्य तत्त्ववित् प्रसंगेन नित्यानित्यविवेकतः अनित्यवितृष्णे नित्यविशेष अवगतये अथ अनन्तरं तत्र वितृष्णानन्तरं नित्यविशेष अतः नित्यविशेष अवगमनार्थं ब्रह्मसूत्रेषु अस्माकं प्रवृत्तिः करणीया इति अस्माकं मते इदानीम् अर्थः। परैः किमुच्यते अथ शब्दस्य? अद्वैतभाष्ये किमुक्तम्? तत्र अथ इति शब्दस्य आनन्तर्यवचनः। यदानन्तर्यम् इति चेत् नित्यानित्यवस्तुविवेकः, इहामुत्रफलभोगविरागः, मुमुक्षुत्वं, शमदमादिसाधनसम्पत् इति साधनचतुष्टयानन्तरम् अतः तस्मात् हेतोः ब्रह्मजिज्ञासा कर्तव्या इति तत्र उपवर्णितं वर्तते अद्वैतभाष्ये। तदिदानीं विचार्यते अनेन महोदयेन। केचित् तत्पूर्वम् एतदपि उच्यते। केचित् किं वदन्ति? कर्मानन्तर्यं वदन्ति। अथ कर्मानन्तर्यमेव तदर्थं भाषन्ते। कर्मज्ञानानन्तरं ब्रह्मजिज्ञासा करणीया इति केचन वदन्ति। तन्न समीचीनम् इति उच्यते। तन्निराकर्तुम् न च अत्र कर्म इति तदर्थम् उक्तं। न च अत्र कर्मसम्पत्त्यानन्तर्यं शक्यं वक्तुम् इति भाष्ये उक्तम्। कर्मसम्पत्त्यानन्तर्यं कर्मसम्पत्त्यनन्तरं ब्रह्मजिज्ञासा करणीया इति न वक्तव्यम्। कर्मसम्पत्तिविरहिणां कुतः तथा कर्मसम्पत्तिमतां तच्छून्यानां कर्मसम्पत्तिरहितानां कर्मसम्पत्ति रहितानां तद्वताम् एवं तद्रहितानाम् इति उच्यते। कर्म आनन्तर्यम् इति उक्तं। कर्मसम्पत्तिमतां तच्छून्यानां कर्मसम्पत्तिरहितानाम् इति तद्वतां तत्सङ्गविरहिणां ब्रह्मजिज्ञासायाः अदर्शनात् इति भाष्ये लिखितम्। कर्मज्ञानानन्तरं ब्रह्मजिज्ञासा कर्तव्या इति न वक्तव्यम्। कुतः न वक्तव्यं नाम कर्म आनन्तर्यम् इत्यस्य तद्वतामपि अर्थात् कर्मसम्पत्तिमतां कर्मसम्पत्तिः येषु वर्तन्ते येषु विद्यते तेषां तथैव कर्मसम्पत्तिविरहिणां च ब्रह्मजिज्ञासायाः अदर्शनात् ते ब्रह्मजिज्ञासां न कुर्वन्ति। येषां समीपे कर्मसम्पत्तिर्वर्तते ते कर्म कुर्वन्ति। येषां समीपे कर्मसम्पत्तिर्नास्ति तेपि ब्रह्मजिज्ञासां नैव कुर्वन्ति। अतः तद्वतां तद्वताम् अपि इति उक्तं। तद्वताम् अपि इति उक्तम्। अतः अर्थात् कर्मसम्पत्तिमतां कर्मसम्पत्तिरहितानां च ब्रह्मजिज्ञासा न क्रियते। कुतः न क्रियते इति चेत् कर्मसम्पत्तिः येषां समीपे वर्तते ते पुनः
ज्ञानिनां सहवासं न कुर्वन्ति कर्मणि एव रताः ते प्रतिदिनं प्रातरुत्थाय अयं यज्ञः भवेत् इमं होमं कुर्मः इति तत्रैव विचारमग्नाः ते अतः ये तत्त्वज्ञानिनः वर्तन्ते ब्रह्मज्ञानिनः वर्तन्ते तेषां समीपमेव ते न गच्छन्ति यदि तेषां समीपं न गच्छन्ति तर्हि कथं वा ब्रह्मसूत्राणाम् अध्ययनं कर्तुं शक्यते अस्माभिः उक्तं किल सत्प्रसङ्गात् सज्जनानां सहवासः अर्थात् ज्ञानिनां सहवासः यदि भवति तर्हि एव अध्ययनं कर्तुं शक्यते परन्तु येषां कर्मसम्पत्तिर्वर्तते ते कर्मणि एव रताः अतः ते तत्त्वज्ञानिनां सहवासं न कुर्वन्ति सत्सङ्गविरहिणां ब्रह्मजिज्ञासायाः अदर्शनात् एवं कर्मसम्पत्तिरहितानां पुनः कथं कर्मसम्पत्तिविरहिणां यत्र कर्मसम्पत्तिविरहिणां केचन वर्तन्ते कर्मसम्पत्तिः नास्ति तेषाम् एवञ्च कर्मसम्पत्तिविरहिणः सत्प्रसङ्गः वर्तते वा ज्ञानिनां सहवासः वर्तते एवञ्चेत् सत्सङ्गादिमतां ब्रह्मसूत्रस्य अध्ययनं कर्तुं तेषां शक्यते नैव कर्मणा ज्ञानमातनोति इति उक्तं किल कर्मणा ज्ञानमातनोति इति वर्तते श्रुतिः अस्माभिः एतस्मिन् जन्मनि अस्माभिरपि तीर्थक्षेत्र अटनादिकं यज्ञयागादिकम् इत्यादि कर्म अस्माभिरपि करणीयम् तेन किं भवति अन्तरङ्गस्य शुद्धिर्भवति अनन्तरं किं भवति सज्जनानां सहवासः भवति ज्ञानिनां सहवासः भवति अनन्तरं किं भवति अध्ययने चतुर्लक्षण्याः अध्ययने प्रवृत्तिं करोति ब्रह्मसूत्राणाम् अध्ययने एवं वर्तते इदानीं येषां कर्मसम्पत्तिः विशेषरूपेण वर्तते तत्त्वज्ञानिनां सहवासः न वर्तते ते पुनः अध्ययनं न कुर्वन्ति ये पुनः तत्त्वज्ञानिनां सहवासः वर्तते परन्तु एतस्मिन् जन्मनि तैः गुरूपसक्तिः गुरुसेवा अन्यान्यकर्माणि नैव समाचरितानि सज्जनानां तत्त्वज्ञानिनां सहवासः तेषां वर्तते किं तेषां ब्रह्मसूत्रेषु प्रवेशः भवति वा भवति नैव कर्म एव न कृतं किल तैः कर्मणा ज्ञानमातनोति इति वर्तते तैः कर्म न समाचरितम् अतः कथम् इति चेत् अतः उच्यते एतस्मिन् जन्मनि तैः कर्म न कृतं परन्तु पूर्वस्मिन् जन्मनि गुरूणां सेवा तीर्थक्षेत्रादीनां दर्शनम् उपवासादीनां करणम् इत्यादिकमपि सर्वमपि कर्म पूर्वस्मिन् जन्मनि कृतम् अतः एतस्मिन् जन्मनि किम् अभूत् साक्षात् तत्त्वज्ञानिनां सहवासः तेषां सञ्जातः अतः ब्रह्मसूत्राणाम् अध्ययने तेषां प्रवेशः भवति इति उच्यते तद्वतामपि सत्सङ्गविरहिणां ब्रह्मजिज्ञासायाः अदर्शनात् केवलं कर्मसम्पत्तिमतां यदि तत्त्वज्ञानिनां सहवासः यदि न भवति तेषां न भवति परन्तु तच्छून्यानामपि
सत्यादिपूतानां सत्प्रसंगिनां दर्शनाच्च सत्यादिपूतानां सत्यादिगुणविशिष्टानां सत्यं वदन्ति ते अतः तेषां पुनः इदानीं तत् ब्रह्मसूत्रेषु अध्ययनम् अस्माकं दृष्टं वर्तते। अतः इदानीं किमुच्यते इति चेत् कर्मणाम् आनन्तर्यम् इति न वक्तव्यम्। यदि कर्मणाम् आनन्तर्यम् इत्येव यदि उच्यते तर्हि यैः एतस्मिन् जन्मनि किमपि कर्म न कृतं साक्षात् तत्त्वज्ञानिनां सहवासः सम्पन्नः ते इदानीं ब्रह्मसूत्राणाम् अध्ययने प्रवृत्ताः सन्ति। तत्र कर्मानन्तर्यं नास्ति। अनन्तरं यैः कर्म इदानीं क्रियमाणं वर्तते कर्म सम्पादितं तैः, परन्तु तत्त्वज्ञानिनां सहवासो नास्ति। एवञ्च कर्मानन्तर्यं तत्त्वज्ञानिनाम् अभावेन तेषां सहवासस्य अभावेन तेपि ब्रह्मसूत्राणि न पठन्ति। अतः कर्मज्ञानानन्तरम् इति न वक्तव्यम्। अथ शब्दस्य अर्थः उभयता व्यभिचारः भवति इति अत्र प्रदर्शितम्। एतदुक्त्वा अनन्तरं पुनः उच्यते तद्वतां तच्छून्यानां कर्मसम्पत्तिरहितानां ननु यत्र कर्मसम्पत्तिविरहिणां सत्सङ्गादिमतां विद्यादयः वर्ण्यन्ते तत्रापि प्राग्भवे कर्मसम्पत्तिरूह्या तस्याः चित्तशोधकतया प्रमाणप्रतिपन्नत्वात्। तत्कुतः वक्तव्यम्? एतस्मिन् जन्मनि तैः कर्म न कृतं, परन्तु सत्सङ्गः उपलब्धः, ब्रह्मसूत्रेषु प्रवृत्तिं कृतवन्तः। कर्मणा ज्ञानमातनोति इति श्रुतिः वर्तते। अतः एतस्मिन् जन्मनि यदि कर्म न कृतं स्यात् तर्हि अस्माभिः तैः पुरुषैः पूर्वस्मिन् जन्मनि यत् कर्म करणीयमासीत् तत्सर्वं कर्म कृतमस्ति इति कल्प्यते। यथा मङ्गलम् एतस्मिन् जन्मनि न कृतं चेदपि ग्रन्थस्य समाप्तिः दृष्टा, तदानीं किं क्रियते? एतस्मिन् जन्मनि साक्षात् ग्रन्थस्य आरम्भं कृतवन्तः, समाप्तिरपि सञ्जाता, मङ्गलाचरणं कृतं वा? नैव कृतम्। एवं चेत् कथं समाप्तिः सम्पन्ना इति चेत् पूर्वस्मिन् जन्मनि तैः अत्यधिकरूपेण मङ्गलं कृतम् अस्ति इति यथा कल्प्यते तथैव अत्रापि कर्मणा ज्ञानमातनोति इति कथनात् कर्म आवश्यकं भवति। अतः पूर्वस्मिन् जन्मनि तत्सर्वं कर्म तैः समाचरितमस्ति। अतः एतस्मिन् जन्मनि केवलं तत्त्वज्ञानिनां सहवासः समुपलब्धः, साक्षादेव ब्रह्मसूत्रेषु ते प्रवृत्तिं कृतवन्तः इति वक्तुं शक्यते। अतः कर्मानन्तर्यम् इति अथ शब्दस्य अर्थः न वर्णनीयः इति उच्यते। अनन्तरं अपि च कर्मणा एव साक्षात् मुक्तिर्भवति किल। एवञ्च ज्ञानं कुतः सम्पादनीयं? कर्मणा एव ज्ञानं भवति, कर्मणा एव मुक्तिः उपलभ्यते वा इति चेत् तत्र उच्यते न कर्मणा न प्रजया न धनेन त्यागेनैकेन मृतत्वमानशो परेण साकं निहितं गुहायां विभ्राजते तत्यतयो वितन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगात्
यदयशुद्धसत्त्वाः ते ब्रह्मकाले परान्तकाले परामृतात् परिमुच्यन्ते सर्वे इति न कर्मणा न प्रजया धनेन त्यागेनैकेन मृतत्वमानचो इति वर्तते। मोक्षप्राप्तिः कदा भवति इति न तदुक्तं। किमुक्तं तत्र? तत्र कर्मणः आवश्यकता नास्ति इति तत्र उक्तं। न कर्मणा न प्रजया धनेन त्यागेनैकेन अमृतत्वमानचो इति वर्तते। केवलं त्यागेनैव ते मोक्षं प्राप्तवन्तः इति उपवर्णितम्। अतः कर्मणां साक्षान् मुक्तिहेतुत्वम् इयं श्रुतिः निराकरोति। अतः साक्षात् कर्मणा एव मुक्तिर्न भवति, परन्तु सर्वैः कर्म आचरितं किल, तत्र तत्र वाक्यानि श्रूयन्ते। अथवा गोमत्यां कृष्णसन्निधौ इति वर्तते। गोमती नद्यां गोमत्याम् अथवा स्नानमात्रेण गोमत्यां कृष्णसन्निधौ इति वर्तते। कृष्णसन्निधौ गोमती नदी वर्तते। तत्र गोमत्यां यदि स्नानं क्रियते तर्हि मुक्तिर्भवति इति उक्तं। काशीमरणान्मुक्तिः इति वर्तते। एवञ्च ये कर्मणा एव मुक्तिरुपलभ्यते इति उक्तं तत्र तत्र इति चेत् तत्र मुक्तिर्नाम मोक्षाख्य मोक्षः इति नार्थः। कः अर्थः? तत्र मुक्तिर्नाम पापान्मुक्तिः इत्यर्थः। केवलं गोमत्यां स्नानमात्रेण मुक्तिर्भवति इत्यस्य अस्माकं पापान्मुक्तिर्भवति इत्येव अर्थः, न पुनः कर्मणा एव साक्षात् मुक्तिर्भवति इति नार्थः। अनन्तरं किमुच्यते इति चेत् कर्मणां अतश्च कर्म आनन्तर्यं नियतम्। अतः कर्मानन्तर्यं साक्षान्मुक्तिहेतुत्वं निराकरोति। एवञ्च कर्म आनन्तर्यं नियतं भवति किल। एवं चेत् कर्मानन्तरं ब्रह्मजिज्ञासा करणीया इति वक्तव्यं स्यात्। यतः न कर्मणा न प्रजया न धनेन त्यागेनैकेन अमृतत्वमानजो इति साक्षान्मुक्तिहेतुत्वं कर्मणां निराकरोति। अतः कर्मानन्तर्यं नियतम् इति चेत् मैवम् यत्र हरिभक्तिरेव चित्तशोधिका मुक्तिजनिका वा उपदिश्यते तत्र कर्मानन्तर्य नियमः व्यभिचारी। अतः उच्यते क्वचित् स्थले किमुच्यते? हरिभक्तिः येषु वर्तते तया हरिभक्त्या किं भवति? अंतःकरणस्य शुद्धिर्भवति। अनन्तरं मुक्तिरपि हरिभक्त्या एव सिद्ध्यति। भक्त्या त्वनन्यया शक्यः अहमेवं विधोर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप इति कथनात् भक्त्यैव तुष्टिमभ्येते हरिः विष्णुः नान्येन केनचित् भक्तिस्त्वेका विमुक्तये इति वर्तते। अतः केवल भक्तिः एव अंतरंगस्य शुद्धिं विधाय मुक्तिं प्रापयति। अतः मुक्तिजनिका उपदिश्यते तत्र तत्र। अतः तत्र कर्म आनन्तर्य नियमः व्यभिचरिष्यति। तत्र कर्म आनन्तर्यम् इति कथं वा वक्तुं शक्यते? अंतःकरणस्य शुद्धिः सञ्जाता, मुक्तिरपि समुत्पन्ना, परन्तु तत्र कर्मणः आनन्तर्यं नास्ति। अतः कर्मानन्तर्यं न वक्तव्यम्।
तदा हि स्मरन्ति पिबन्ति ये भागवतम् आत्मानः सताम् इत्यादि तदेव उच्यते। न च भक्तिरपि कर्म अतः ये भागवतरसं पिबन्ति तेषां पुनः उत्तममोक्षः उपलभ्यते इति उच्यते। अतः तदुक्तं साधवः ये वर्तन्ते भगवतः आत्मस्वरूपविषये इति उच्यते। करतलगता एव भवति इति तत्र लिखितं वर्तते। अतः भक्त्या एव अंतःकरणस्य शुद्धिर्भवति मुक्तिरपि भवति इति अत्र उच्यते। अतः यत्र भक्त्या एव अंतःकरणशुद्धिः जायते ब्रह्मजिज्ञासाम् अपि मुक्तिरपि भवति तत्र कर्म आनन्तर्यं नास्ति। अतः कर्म आनन्तर्यम् इति न वक्तव्यम्। एवञ्च पुनः अत्र अयं प्रश्नः भवत्येव। किमिति प्रश्नः भवति? किमिति चेत् भक्तिः क्रियते, भगवद्भक्तिः क्रियते, तया भगवद्भक्त्या किं भवति? अन्तरङ्गशुद्धिरपि भवति, अनन्तरं मुक्तिरपि भवति। एवञ्च कर्मणा ज्ञानमातनोति इति न भवत्येव इति अस्माभिरुक्तम्। अतः पुनः स तु वदति नैव भोः, भक्तिः क्रियते वा न वा भगवति? भक्तिः श्रीकृष्णे भक्ति क्रियते, तेन किं भवति? अंतःकरणस्य शुद्धिर्भवति। केषाञ्चित् अंतःकरणस्य शुद्धिः कर्मणा न, भक्त्या एव अंतःकरणस्य शुद्धिर्भवति। नाम भक्तिः नाम का? स्नेहप्रवाहः किल भक्तिः नाम। एवञ्च तदपि कर्म एव। भक्तिरपि एकं कर्म भवति किल। अतः कर्मणा एव चित्तशुद्धिः सञ्जाता इति। यत्र भक्त्या अंतःकरणस्य शुद्धिः भवति अनन्तरं मुक्तिरपि आगच्छति तत्र अंतःकरणशुद्ध्यर्थं भक्तिरावश्यकी। भक्तिः अपि किञ्चित् कर्म इत्येव उच्यते। एवञ्च कर्मणा ज्ञानमातनोति इति यद्वर्तते तत् समीचीनं भवति। कर्मणा किं भवति? अंतःकरणस्य शुद्धिरपि इदानीं समुत्पन्ना वर्तते इति वक्तुं शक्यते किल इति केचन आक्षिपन्ति। परन्तु अतः इति न वाच्यम्। अतः तथा न वक्तव्यम्। योगास्त्रयो मया प्रोक्ता नृणां श्रेयो विदित्सया ज्ञानं कर्म च भक्तिश्च नोपायः अन्यो हस्ति अन्यः इहास्ति कर्हिचित् इत्यादि स्मरणात्। अतः अस्माभिः उच्यते साक्षात् श्रीकृष्णः एव एवं वदति। किं वदति इति चेत् योगास्त्रयो मया प्रोक्ताः इति। नृणां मुक्त्यर्थं मया त्रयः योगाः उक्ताः। ते कर्मयोगः, भक्तियोगः, ज्ञानयोगः इति उक्तम्। यदि भक्तिरपि यदि कर्मस्वरूपमेव भवति तर्हि कुतो वा श्रीकृष्णः कर्मयोगः भक्तियोगः इति
विभज्य वदति। अतः भक्तिः एकं कर्म इति कृत्वा कर्मयोगः इति वक्तुं न शक्यते। विभिन्नरूपेण भगवान् एव तथा उक्तवान् वर्तते इत्युच्यते। अतः अस्माभिः तदपि चिन्तनीयं भवन्ति। योगास्त्रयो मया प्रोक्ता नृणां श्रेयो विदित्स्य दानं कर्म च भक्तिश्च इति उक्तं। ज्ञानयोगः कर्मयोगः भक्तियोगः इति न उपायः अन्यः इह अस्ति। अन्यः उपायः नास्ति कर्हिचित् इत्यादि स्मरणात् केचिन्नित्यानित्यवस्तु विवेकाद्य अर्थात् अतः कर्म आनन्तर्यं ब्रह्मसूत्राणां न वक्तव्यम्। अथ कर्म संपत्त्यनन्तरं कर्म अनन्तरं ब्रह्मजिज्ञासा कर्तव्या इति अथशब्दस्य अर्थः न वर्णनीयः। पुनः केचित् किं वदन्ति, नित्यानित्यवस्तु विवेकः, इहामुत्र फलभोगविरागः, मुमुक्षुत्वम्, अनन्तरं शमदमादिसाधनसम्पत् इति साधनचतुष्टयानन्तरम् इति अथशब्दस्य अर्थं वदन्ति। किं तत्समीचीनं वा इति चेत् नित्यानित्यवस्तुविवेकाद्यानन्तर्यं तदर्थं भाषन्ते तन्निरासाय आह न च नित्य इति। अतः तन्मतस्य निरासनार्थम् अत्र भाष्ये किमुच्यते, न च नित्यानित्यविवेकादि साधनचतुष्टय सम्पत्त्यानन्तर्यं शक्यं वक्तुम्। एतद् वक्तुं न शक्यं, समीचीनं न भवति। यतः वक्तुम् आप्राक् तस्याः दौर्लभ्यात्। अतः उच्यते ब्रह्मसूत्राणाम् अध्ययनात् पूर्वमेव यस्य कस्यापि पुरुषस्य नित्यानित्यवस्तु विवेकः, इहामुत्र फलभोगविरागः, मुमुक्षुत्वं, शमदमादि साधन संपत् इत्यादिकं पूर्णरूपेण नैव उपलभ्यते। अतः तदानन्तर्यं ब्रह्मसूत्राणाम् अध्ययनं प्रति तदानन्तर्यं न वक्तव्यम् इति उच्यते। तस्याः दौर्लभ्यात् सत्प्रसंगशिक्षा अपरभाव्यत्वाच्च सत्प्रसंग। अतः केषाञ्चित् यदि एवमुच्यते, केषाञ्चित् किं भवति, यदा ज्ञानिनां सहवासः सम्पन्नः तदानीम् एव किं भवति, तत्र ब्रह्मज्ञानादिकं लब्धुं शक्यते। ब्रह्मज्ञानिनां सहवासः सञ्जातः साक्षादेव। अतः वेदान्तानाम् अध्ययनं कर्तुं प्रवृत्तः, सूत्राणाम् अध्ययनं कर्तुं प्रवृत्तः सः। कुतः इति चेत् तस्य सत्प्रसङ्गः उपलब्धः तस्य। एवञ्च तत्र पुनः नित्यानित्यवस्तुविवेकः, इहामुत्र फलभोगविरागः, शमदमादिसाधनसम्पत्, मुमुक्षुत्वम् इत्यादि चतुर्णां तत्र उपलब्धिः नास्ति। अथापि ब्रह्मसूत्रेषु अध्ययनार्थं सः प्रवृत्तवान्। अतः कारणं नास्ति, कार्यं विद्यते। अतः व्यभिचारदोषः समुत्पन्नः। कारण असत्वे कार्य असत्वं, कारणसत्वे कार्यसत्वम् अन्वयसहचारः, कारणाभावे कार्याभावः भवेत्। व्यतिरेकसहचारः, व्यतिरेकसहचारो नास्ति। अतः व्यभिचारः समुत्पन्नः। कारणं किमिति उच्यते भवद्भिः अथशब्दस्य, नित्यानित्यवस्तुविवेकः, इहामुत्र फलभोगविरागः, शमदमादि साधनसम्पत्मुमुक्षुत्वम् इति चत्वारि साधनानि इति उच्यन्ते, तन्नास्ति। एवञ्च कारण अभावः, परन्तु कार्यं वर्तते। चतुर्दलक्षणां प्रवृत्तिं कुर्वन्ति। अतः कारणाभावेपि कार्यसम्पत्तिर्वर्तते इति
व्यतिरेकव्यभिचारः अत्र प्रसज्यते। अद्य व्यभिचारदोषः भवति। अतः साधनचतुष्टयसम्पत्त्यनन्तरम् इति न वक्तव्यम् इति अत्र पुनः तन्मतमपि विशेषरूपेण खण्डितं दृश्यते। अनन्तरं तदप्तज्ञानाः खलु देशिकभावानुसारिणः सनिष्ठादि भेदात् त्रिधा भवन्ति। तदेव उच्यते तदवाप्तज्ञानाः खलु देशिकभावानुसारिणः। अनन्तरं तदुच्यते तस्याः चादुनश्चतुष्टयसम्पत्तेः तत्त्वज्ञ सत्प्रसंगात् पूर्वं दुर्लभ्यत्वात् इत्यर्थः। सत्प्रसंगेन शिक्षायां सत्यां ततः परस्मिन् काले सा सम्पत्तिः भवितुं युक्ता। अतः एवं वक्तव्यं। प्रथमतः सत्प्रसंगः आवश्यकः इति वक्तव्यम्। सज्जनानां तत्त्वज्ञानिनां सहवासः अस्माकं भवेत्। यदि स एव न भवति तर्हि अन्यत् सर्वं विद्यते, पठितुं न शक्यते, कथं पठनीयम् इति जिज्ञासा भवति। अतः सत्प्रसंगेन शिक्षायां सत्याम् अर्थात् सत्प्रसंग अनन्तरं परस्मिन् काले सा सम्पत्तिः भवितुं युक्ता। तत्प्रसंगे यदि एतत् सर्वम् उपलभ्यते तर्हि तदनन्तरम् एव नित्यानित्यवस्तुविवेकः, इहामतर्बलभोगविरागः, मुमुक्षुत्वं, शमदमादिसाधनसम्पत् इत्यादिकं सर्वमपि तदनन्तरम् उपलभ्यते। अनन्तरम् एतदुच्यते पुनः भाष्ये तद्वाप्तज्ञानः खलु देशिकभावानुसारिणः भावानुसारिणः सनिष्ठादिभेदात् त्रिधा भवन्ति इति उक्तम्। शिक्षा विद्याग्रहणं, विद्या च शाब्दी विद्या तद्वाप्त इति। एवञ्च देशिकभावानुसारिणः तद्वाप्तज्ञानाः इति। सत्प्रसंगात् लब्ध विद्या इत्यर्थः। सत्प्रसंगेन केषां येषां विद्या लब्धा वर्तते ते पुनः आगमिष्यन्ति इत्यर्थः। देशिक आचार्यः, देशिकः इत्यस्य कः अर्थः इति चेत् आचार्यः इत्यर्थः। देशिकभावानुसारिणः अर्थात् आचार्यभावं ये अनुसरन्ति ते इत्यर्थः। ब्रह्मविद्या ब्रह्मविद्यैव इति उक्तं भाष्ये। तदेव देशिकभावानुसारिणः सनिष्ठादिभेदात् त्रिधा भवन्ति इति उक्तं। ब्रह्मविद्यैव इति कर्मैव ज्ञानकर्मणि वा मुक्तिहेतुः इति निरस्तम्। एवं कर्मेण उक्तत्वात् पुनः कर्मैव ज्ञानकर्मणि वा मुक्तिहेतुः इति निरस्तम्। अतः कर्मैव मुक्तिहेतुः इति ये वदन्ति तेषां मतं निरस्तं ज्ञातव्यम्। अनन्तरं के किं कुर्वन्ति? ज्ञानमपि आवश्यकं, कर्मापि आवश्यकं भवति, उभयमपि मुक्तिं प्रति कारणम् इति केचन वदन्ति। तदपि इदानीं निरस्तम् अभूत्। अतः आत्मानुसन्धि प्रधानत्वात् एतच्च उपरि विस्फुटीभवति, विस्फुटीभावी। आत्मानुसन्धि प्रधानत्वात् एतच्च उपरि विस्फुटीभावी। प्रथमतः आत्मानुसन्धानम् आवश्यकं भवति, तदनन्तरमेव
एतत् नित्यानित्यवस्तुविवेकः यः मत्र बलभोगविरागः मुमुक्षुत्वं शमदमादिसाधनसम्पत् इत्येतत् यद्वर्तते तत्सर्वम् अनन्तरम् आगमिष्यति। अनन्तरं भाष्ये किमुच्यते इदानीं? निष्ठया कर्माणि आचरन्तः सनिष्ठाः, निष्ठया कर्माणि आचरन्तः सनिष्ठाः, लोकसञ्जिगृक्षया तानि आचरन्तः परिनिष्ठिताः। परिनिष्ठिताः इत्यत्र निष्ठया केचन कर्माणि आचरन्ति ते सनिष्ठाः, लोकसञ्जिगृक्षया तानि आचरन्तः परिनिष्ठिताः। परिनिष्ठिताः इत्यस्य अर्थः कः इति चेत् लोकसङ्ग्रह आकाङ्क्षेन केचन कर्म आचरन्ति ते परिनिष्ठिताः। ध्यानमेव अनुतिष्ठन्तः निरपेक्षाश्च केचन भवन्ति, ते पुनः परिनिष्ठिताः न ततोपि अधिकाः। अतः सनिष्ठाः परिनिष्ठिताः ततोपि अधिकरूपेण ज्ञानवन्तः निरपेक्षाश्च सर्वे ह्येते ब्रह्म विद्यया एव स्वभावानुसारं परं ब्रह्म गच्छन्ति इति उपरि उपरि विशदी भविष्यन्ति। अतः एते सर्वे एव ब्रह्मविद्यायाः अधिकारिणः इति उपरि उपरि विशदी भविष्यन्ति। पुनः उत्तरोत्तर अस्माभिः कः ब्रह्मणः अधिकारी तत्र अधिकरणानां कथनसन्दर्भे एव अधिकारी कः इति उच्यते, तदानीमेव विशदी भविष्यन्ति इति उच्यते। ननु ओङ्कारश्च शब्दश्च द्वौवेतो ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातो तेन माङ्गलिका उभौ इति स्मृतेः मंगल वा अथ शब्दार्थः शास्त्रारंभे हि शिष्टाः विघ्ननाशाय तदाचरन्ति इति चेन्मैवम्। उपलब्धं वा भवताम्? हरि ओम्। उपलब्धं वा? कश्चन विरामः आवश्यकः। रेकार्ड् स्टाप् करोतु भगिनी।